ॐ नमो भगवते वासुदेवाय। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् नम्राणां सन्निधत्ते सततम् अपि पुरैस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाडे द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलगत्प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडं घण्टोदन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्कारिपङ्गेरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवार्तिच्छिदम् पठन्तो नामानि प्रमदपरसिन्धौ निबदिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणगदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसम् भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमपि ते चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकम् 53 ധേണുകാസുരവധം अतीत्य बाल्यं जगदां पदे त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तदा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारभदास्तदायत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगादेनुककाननं त्वम् उत्तालतालीनिवके त्वदुक्त्या बलेन धूतेद बलेन दोर्भ्यां मृदुकरश्चाभ्यपतत्पुरस्तात् फलोत्करोदेनुगदानवोऽपि समुद्यदो दैनुकपालनेहं कथं वधं दैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौखयोधारमजीखनस्त्वं तदीयभृत्यानभिजम्बुकत्वेनोपागतानग्रज संयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिघ्नदि त्वय्यद जम्बुकौखं स नामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येदि सुरैर्नुतस्त्वं सत्यं फलं जातमिहेदिहासि बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्धि बृहन्दितानि फलानि मेदोबरभृन्दि भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौखं वहद्भिरागा खलु बालकैस्त्वं हदो हदो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेदि जीवेदि नुदो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।